ओम श्री गणेशाय नमः। अथ श्री प्रदोषस्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमूलबणमसारमवाप्य जन्तो, सारोऽयमीश्वर पदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जिनत्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो, वेणुं दधत पदमजम्। स्थाल्लोन्निद्रकरो रमा भगवती, गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः। सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं। गन्धर्वयक्षपतगोरगसिद्धसाध्य, विद्याधरामरवराप्सरसां गणाश्च। ये त्रिलोकनिलया सहभूतवर्गाः, प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव, पूज्योऽथ नान्ये हरिपदमजाद्याः। तस्मिन् महेशे विधिवेज्यमाने, सर्वे प्रसीदन्ति सुरादिनाथाः। एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी। तद्दोष परिहारार्थं शरणां यातु शङ्करम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमि, सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमूलबणमसारमवाप्य जन्तो, सारोऽयमीश्वर पदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनार्चितं शिवमपि प्रणमन्ति चान्ये। एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्, ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र, सौभाग्यसम्पदधिकास्त इहैव लोके। कैलासशैलभुवने त्रिजगज्जिनत्रीं, गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो, वेणुं दधत पदमजम्। स्थाल्लोन्निद्रकरो रमा भगवती,
गेय प्रयोगान्विता विष्णुः सान्द्र मृदंगवादन पटुर देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोष समये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्र मृदंगवादन पटुर देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोष समये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा
येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोज पूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च
येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य
कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने
सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे
नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं
शरणां यातु शङ्करम् सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोज पूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजम् स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोज पूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजम् स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता
विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तो सारोऽयमीश्वरपदाम्बुरुहस्य सेवा
येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोष समये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषदृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्रा ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च
येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसो घ्रिसरोजपूजां नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्थाल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्षपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करं सत्यं ब्रवीमि परलोकहितं ब्रवीमि सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि संसारमूलबणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनार्चितं शिवमपि प्रणमन्ति चान्ये एतत् कथां श्रुतिपुटैर्न पिबन्ति मूढास् ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य
कुर्वन्त्यनन्यमनसोऽङ्घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलासशैलभुवने त्रिजगज्जिनत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत पदमजं स्ताल्लोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपटुर्देवः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपतिं गन्धर्वयक्ष्यपतगोरगसिद्धसाध्य विद्याधरामरवराप्सरसां गणाश्च येऽन्ये त्रिलोकनिलया सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपदमजाद्याः तस्मिन् महेशे विधिवेज्यमाने सर्वे प्रसीदन्ति सुरादिनाथाः एष ते तनयः पूर्व जन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्ये न दानाद्यः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनी तद्दोष परिहारार्थं शरणां यातु शङ्करम्।